Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam Dashakam 43 Shloka 4 Tavat sa dana vavaraha Tavat sa dana vavaraha Tavat sa dana vavaraha Apicha dina murtihi Apicha dina murtihi Apicha dina murtihi Tavat sa dana vavaraha Apicha dina murtihi तावत्स दानववरोऽपि च दीनमूर्तिः तावत्स दानववरोऽपि च दीनमूर्तिः तावत्स दानववरोऽपि च दीनमूर्तिः तावत्स दानववरोऽपि च दीनमूर्तिः भावत्क भारपरिधारण भावत्क भारपरिधारण भावत्क भारपरिधारण लूनवेगः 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 भावत्क भारपरिधारण लूनवेगः भावत्क भारपरिधारण लूनवेगः भावत्क भारपरिधारण लूनवेगः तावत्स दानववरोऽपि च दीनमूर्तिः भावत्क भारपरिधारण लूनवेगः तावत्स दानववरोऽपि च दीनमूर्तिः भावत्क भारपरिधारण लूनवेगः संकोचम आप संकोचमाप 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 तत् अनु तदनु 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 क्षत पांसु घोषे क्षत पांसु घोषे क्षत पांसु घोषे संकोचमाप तदनु क्षत पांसु घोषे संकोचमाप तदनु क्षत पांसु घोषे संकोचमाप तदनु क्षत पांसु घोषे घोषे व्यतायत घोषे व्यतायत घोषे व्यतायत भवत् जननी निनादः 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 घोषे व्यातयत भवत् जननी निनादः घोषे व्यातयत भवत् जननी निनादः घोषे व्यातयत भवत् जननी निनादः संकोचमाप तदनु क्षतपांसु घोषे घोषे व्यतायत भवत् जननी निनादः संकोचमाप तदनु क्षतपांसु घोषे घोषे व्यातयत भवत् जननी निनादः संकोचमाप तदनु क्षतपांसु घोषे घोषे व्यतायत भवत् जननी निनादः तावत्स दानववरोऽपि च दीनमूर्तिः भावत्क भारपरिधारण लूनवेगः संकोचमाप तदनु क्षतपांसु घोषे घोषे व्यतायत भवत् जननी निनादः तावत्स दानववरोऽपि च दीनमूर्तिः भावत्क भारपरिधारण लूनवेगः संकोचमाप तदनु क्षतपांसु घोषे घोषे व्यतायत भवत् जननी निनादः तावत्स दानववरोऽपि च दीनमूर्तिः भावत्क भारपरिधारण लूनवेगः संकोचमाप तदनु क्षतपांसु घोषे घोषे व्यतायत भवत् जननी निनादः
तावत् सदा नववरोऽपि च दीनमूर्तिः भावत्कभारपरिधारणलूनवेगः सङ्कोचमापतदनुक्षतपांसुघोषे घोषे व्यतायत भवज्जननी निनादः तावत् सदा नववरोऽपि च दीनमूर्तिः भावत्कभारपरिधारणलूनवेगः सङ्कोचमापतदनुक्षतपांसुघोषे घोषे व्यतायत भवज्जननी निनादः तावत् सदा नववरोऽपि च दीनमूर्तिः भावत्कभारपरिधारणलूनवेगः सङ्कोचमापतदनुक्षतपांसुघोषे घोषे व्यतायत भवज्जननी निनादः।